स्वस्तिर स्वस्तिर ओं तछयोरवृणीमहे गातम्यज्ञा गातमग्रपे दैवे स्वस्तिरस्तु स्वस्तिर्माजेभ्य ऊर्धुंज गात भेषजस्तु द्विपदे षतुष्पद शातिशा ध ॐ सहस्रचीरुषा पुरुषः सहस्राक्षस्सहस्रपात् सभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्य यशानः यदन्येना तिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि भूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदैत् पुरुषः पादो अस्नेहाभवात्पुनः ततो विश्वव्यक्रामत् साशनानशने अभि तस्माद्विरा न जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा इग्नमतन्वत वसन्तो अस्या सीताज्यम्

सम्भृतं पृषदाज्यं पशोग्रस्ताग्क्रे आरण्यान् ग्राम्याश्चये तस्माद्यज्ञात् सर्वहुतः रुचः जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा तस्माद अजायन्त एके चो भयादतः गावोहजग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कतिधाव्यकल्पयन् मुखं किमस्य कौ बाहु कोरूपादा उच्येते ब्राह्मणो अस्य मुखमासीत् बाहूराजन्यः कृतः पूर्वतदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीर्ष्णौ द्यौ समवर्तत पद्भ्याम् भूमिर्दिश श्रोत्रा आते तथा लोकागौ अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिशस्यतस्रः तमेवमं विद्वार अमृतय भवते नान्य पंथा अयनाय विद्यते यज्ञेन यज्ञमयजन्ते देवाः तानि धर्माणि प्रथमान्यासन्न तेहनाकम महिमानस् सज्न्ते यत्र पूर्वे साध्या सन्ति देवाः तद्भसंभूत पृथ्वीरसा आच विश्वकर्मण समवर्तताधी तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे एदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमस परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्ता विद्यते यनाय प्रजापतिश्शरतिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति यो परीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवाना पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं रामनो विद्यात् तस्य देवा असनुवशे ए श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् उ इष्टं मनीषाण अमं मनीषाण सर्वं ॐ तच्छञ्यो रामृणीमहे यादुम यज्ञाया जातुम यज्ञपदये नैवे ईश्वस्त्रस्तुनाः स्तुर्मानुचेब्धः ऊर्ध्वं दिगात भेजजम चन्नो अस्तद्विपदे चञ्जदुष्पने ॐ शान्तिः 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 ईशान सर्व विद्यानां ईशरा सर्व भूतानां ब्रह्मादिपति ब्रह्मनोदिपति ब्रह्मा, ब्रह्मा। शिवमे असु सदा शिवो ॐ हरिः ॐ एतत् फलम् श्री परमेश्वरार्पणमस्तु